सजङ्घालो भवेदेव गुरुराजप्रसादतः सोमशौर्योपरागे च पुष्यार्कादिसमागमे सजङ्घालो भवेदेव गुरुराजप्रसादतः सोमशौर्योपरागे च पुष्यार्कादिसमागमे सजङ्घालो भवेदेव गुरुराजप्रसादतः सोमशौर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदं स्तोत्रम् अष्टोत्तरशतं जपेत् भूतप्रेतपिशाचादिपीडा तस्य न जायते योऽनुत्तममिदं स्तोत्रम् अष्टोत्तरशतं जपेत् भूतप्रेतपिशाचादिपीडा तस्य न जायते योऽनुत्तममिदं स्तोत्रम् अष्टोत्तरशतं जपेत् भूतप्रेतपिशाचादिपीडा तस्य न जायते एतत् स्तोत्रं समुच्चार्य गुरोर्वृन्दावनान्तिके दीपसंयोजनाज्ञानं पुत्रलाभो भवेद्ध्रुवम् एतत् स्तोत्रं समुच्चार्य गुरोर्वृन्दावनान्तिके दीपसंयोजनाज्ञानं पुत्रलाभो भवेद्ध्रुवम् एतत् स्तोत्रं समुच्चार्य गुरोर्वृन्दावनान्तिके दीपसंयोजनाज्ञानं पुत्रलाभो भवेद्ध्रुवम् सजङ्घालो भवेदेव गुरुराजप्रसादतः सोमशौर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदं स्तोत्रमष्टोत्तरशतं जपेत् भूतप्रेतपिशाचादिपीडा तस्य न जायते एतत् स्तोत्रं समुच्चार्य गुरोर्वृन्दावनान्तिके दीपसंयोजनाज्ञानं पुत्रलाभो भवेद्ध्रुवम् सजङ्घालो भवेदेव गुरुराजप्रसादतः सोमशौर्योपरागे च पुष्यार्कादिसमागमे योऽनुत्तममिदं स्तोत्रम् अष्टोत्तरशतं जपेत् भूतप्रेतपिशाचादिपीडा तस्य न जायते एतत् स्तोत्रं समुच्चार्य गुरोर्वृन्दावनान्तिके दीपसंयोजनाज्ञानं पुत्रलाभो भवेद्ध्रुवम्।